श्रीगणेशाय नमः। श्री गुरुभ्यो नमः। ओम परम गुरुभ्यो नमः। ओम परमेष्टि गुरुभ्यो नमः। ओम श्री सरस्वत्यै नमः। मुदाकरान्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनाथकैकनायकं विनाशिते भदैत्यकं नताशुभा सुनाशकं नमामि तं विनायकं नमामि तं विनायकम्। ओके। ओमश्च श्रीचण्डिकवशश्च ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवताङ्गन्या सप्तमातरो बीजं दिगबन्धदेवता तस्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशतीपाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ यद्गृह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कश्चिच्चिदाख्यातं तन्मे ब्रूहि पितामहौ। ब्रह्मोवाच अस्ति गृह्यतमं विप्रौ सर्वभूतोपकारकं दिव्यास्तु कवचं पुण्यं तच्छृणुस्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनेति च सप्तमं कालरात्रेति महागौरीति चाष्टमम्। नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः उक्तानेतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयार्तः शरणं गतः। न तेषां जायते किञ्चित् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। यस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशि रक्षते तान्न संशयः। प्रेतसंस्था चामुण्डा वाराही महिषासना ऐन्द्रिगज समारूढ़ा वैष्णवी गरुडासना माहेश्वरी वृषारूढ़ा कौमारी शिखवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया। श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढ़ा सर्वाभरणभूषिता। इत्येता मातरः सर्वः सर्वयोगसमन्वितः नानाभरणसौभाग्य नानारत्नोपशोभितः। दृश्यन्ते रथमारूढ़ा देव्यः क्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं। कीटकं तोमरं चैव परशं पाशमेव च कुन्तायुधं त्रिशूलं च सार्गमायुधमुत्तमम्। दैत्यानां देहनाशाय भक्तानां अभयाय च धारयन्त्यायुधानित्यं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिने। त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनि प्राच्यां रक्षतु मामेन्द्री आग्नेयाम् अग्निदेवता। दक्षिणे वतु वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी। उदित्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् अधस्ताद्वैष्णवी तथा। एवं दश दिशो रक्षेत् चामुण्डा सर्ववाहना जया मे चाग्रतः पातु विजया पातु पृष्ठतः। अजिता वाम पार्श्वे तु दक्षिणे च पराजिता शिखामुद्योतिनी रक्षेत् उमामूर्ध्नि व्यवस्थिता। मालाधरे ललाटे च भ्रवो द्रक्षे यशस्विने
त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलो कालिका रक्षेत् कर्णमूले तु शङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षत कौमारी कण्ठदेशे च चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षे चिम्बुकं रक्षेत् भाचं वै सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिकण्ठे नलिकां नलकूबरी स्कन्दयोस्खड्गिनी रक्षेत् बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् दम्बिका चाङ्गुलीषु च नखान् शूलेश्वरी रक्षेत् कुक्षो रक्षेत् कुलेश्वरी स्तनौ रक्षेन् महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्यैश्वरी तथा पूतना कामिका मेढं कूदे महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंहे च पादपृष्ठे तु तैजसी पादाङ्गुलेषु श्रीरक्षेत् पादादस्थलवासिनी नखाण्डष्टा कराली च केशांश्चैवोर्धकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमध्यावसामांसा न्यस्ते मेधांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वाला मभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् सायां सत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षन्मे धर्मधारणे प्राणापानौ तथा व्यानम् उदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी तत्त्वं रक्तमश्चैव रक्षन्नारायणी सदा आयु रक्षतु वाराहि धर्मं रक्षतु वैष्णवी यशः कीर्ति च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशुन्मे रक्ष चण्डिकै पुत्रान् रक्षेन् महालक्ष्मी भार्यां रक्षतु भैरवी पन्थानं सुपथा रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेतु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं नु गच्छेत्तु यदिच्छेत् शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितां परमेश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्य सङ्ग्रामे स्वपराजितः त्रैलोक्ये तु भवत्पूज्यो कवचेनावृतः पुमान् इदं तु दिव्या कवचं देवानामपि दुर्लभं य पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्ये स्वपराजितः जीवेद्वर्षशतं साग्रम् अपमृत्यो विवर्जितः नश्यन्ति व्याधयः सर्वे लुता विस्फोटकादयः स्थावरं जङ्गमं चैव कुत्रिं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चैव जलजाश्चोपदेशिकाः जाकूलजामाला डाकिनी साकिनी तथा अन्तरिक्षचरागोरा डाकिन्यश्च महाबलः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवैतालाः कुष्माण्डा भैरवादयः नश्यन्ति दर्शनातस्य कवचैरधि संस्थिते मानोन्नतिर्भवेद्राग्नौ तेजो वृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद् भूमण्डलं दत्ते सशैलवनकाननं तावत् तिष्ठन्ति मेदिन्यां सन्तति पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते ॐ दिव्या कवचम् अथ अर्गलास्तोत्रम् ॐ अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णु ऋषिः अनुष्टुप्छन्दः महालक्ष्मीर्देवता श्रीजगदम्बा प्रीतये सप्तशतीपाठाङ्गत्वेन जपे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच जयन्ति जयन्ती मङ्गलाकाली
भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। जय त्वं देवी चामुण्डे जय भूतार्तिहारिणे जय सर्वगते देवी कालरात्रे नमोस्तुते। मधुकैटभविद्रावि विधातृवरदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। महिषासुरनिर्नाथि भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि। रक्तबीजवधे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। सम्भश्चैव निसम्भश्य धम्रासक्षमर्दने रूपं देहि जयं देहि यशो देहि द्विषो जहि। वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। अचिन्त्यरूपचरिते सर्वशत्रुविनाशिने रूपं देहि जयं देहि यशो देहि द्विषो जहि। न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि दिशो जहि। त्वद्भ्यो भक्तिपूर्वत्वं चण्डिकेभ्यादिनाशिने रूपं देहि जयं देहि यशो देहि द्विषो जहि। चण्डिके सततं ये त्वाम् अर्चन्तीह भक्तितः रूपं देहि जयं देहि यशो देहि दिशो जहि। देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि। विदेहि द्विषतां नाशं विदेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि दिशो जहि। विदेहि देवि कल्याणं विदेहि परमां त्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि। सुरासुरशिरोरत्न निदृष्टरणनेम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि। प्रचण्डदैत्यदर्पग्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि दिशो जहि। चतुर्भुजे चतुर्वक्त्रौ संस्थिते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्विषो जहि। कृष्णेन संस्थिते देवी सस्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि। हिमाचलसुतानाथौ संस्थिते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्विषो जहि। इन्द्राणीपति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि। देवी प्रचण्डदुर्दण्डौ दैत्यदर्पविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। देवी भक्तजनोद्दाम दत्तानन्दोदयम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि। पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारौ सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नर सतो सप्तशती संख्या वरमाप्नोति सम्पदाम्। ॐ देव्यार्घ्लास्तोत्रं अथ त्रिकिलकमौ होमश्च त्रिकिलकमन्त्रस्य शिवऋषि अनुष्टुप्छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थे सप्तशतीपाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्ते निमित्ताय नमः सोमार्धधारिणे। सर्वमेतद्विजानीयान् मन्त्राणामपि कीलकं सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः। सिद्ध्यन्त्यच्चाटनादेने वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम्। समग्राण्यपि सिद्ध्यन्ति लोकसङ्कामिमां हरौ कृत्वा निमन्त्रयामाशौ सर्वमेवामिदं शुभम्। स्तोत्रं वे चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्ति न च पुण्यस्य तां यथा वन्यन्त्रणाम्। सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः। ददाति प्रतिगृह्णाति नन्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितम्। यो निष्किलां विदायेनां नित्यं जपति संस्फुटं स सिद्धः स गणस्योऽपि गन्धर्वो जायते नरः। न चैवाप्यततस्तस्य भयं क्वापीह जायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नो मिदं प्रारभ्यते बुधै। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रै सम्पतिरुच्चकैः भवत्यैव समग्रापि ततः प्रारभ्यमेव तत्
ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परो मोक्ष स्तूयते सा न किञ्जनैः। जय जय श्रीदेव्या किलकतोत्रं सम्पूर्णम् रात्रिसूक्तम् ॐ विश्वेश्वरीं जगद्धात्रीं तिथि संहारकारिणीं निन्द्रां भगवतीं विष्णौ रतुलां तेजसः प्रभु ब्रह्मोवाच त्वं स्वाहा त्वं सदा तं हिं वसटकारस्थिरात्मिका शुद्धा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जन्नी परा त्वयि तद्धार्यते विश्वं त्वयि तत्सृज्यते जगत् त्वय्येतत्पालिते देवी त्वमच्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं तिथिरूपा च पालने तथा सम्मतिरूपान्ते जगत्तुश्च जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महेश्वरी प्रकृति त्वं च सर्वश्च गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरीस्तं ह्रींस्तं बुद्धिर्बोधलक्षणा लज्जा पुष्टि तथा तुष्टि त्वं क्षान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणौ भुसुण्डीं परिधायुधा सौम्या सौम्यतराशेष सौम्येभ्यस्तति सुन्दरी परापरायणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वात् किलात्मिके तच्च सर्वश्च या शक्तिः सा त्वं किं तु यशे तदा यया त्वया जगत्सृष्टा जगत्पात्यत्यो जगत् सोऽपि निद्रावशं नीतः कस्त्वं स्तोतुमिहेश्वर विष्णुः शरीरग्रहणो महमीशान एव च कारिस्तास्ते यतो कस्त्वं कौस्तुस्तु शक्तिमान् भवेत् सा त्वमित्त्वं प्रभावेश्वै रुदारै देवी संस्तुताः मोहयेतो दुरादर्श वसुरौ मधुकैटभो प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामच्च हन्तुमेतौ महासुरौ ॐ प्रथमोऽध्यायः ॐ प्रथमचरितस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री सन्धः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं त्रिमहाकाली प्रीत्यर्थे प्रथमचरितजपे विनियोगः अथ ध्यानम् खड्गं चक्रगदैषु चापपरिगां शूलं भुसुण्डिं शिरौ शङ्खं सन्ददतिं करस्त्रिणीनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमाश्च पादसकां शिवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजौ हन्तुं मधुं कैटभम् ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेयुवाच सावर्णी सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामयः तदुत्पत्तिं विस्तरात् गतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागौ सावर्णीस्तनयोरभः स्वारोचिषेन्तरे पूर्वं चैत्रवंश समुद्भव सुरथो नाम राजाभूत् समस्य स्थितिमण्डले तश्च पालतः सम्यक् प्रजापुत्रौ निवृतान् बभूवस्तत्र बहुभुवः कोलाविद्वंसिनस्तदा तस्य तैरभवद्युद्धम् अतिप्रबलदण्डिनः न्यूनैरपि शतैर्युद्धे कोलाविद्वंसिभिर्जितः ततस्वपूर्वमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मनैः कोशो बलं चापरुतं तत्रापि स्वपुरे ततः तस्मृगयाभ्याजेन हतस्वाभ्यस भूपति एकाकिरहिमारुह्य जगाम गहनं वनं स तत्राश्रममद्राक्षित् द्विजवर्यस्य मेधसः प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितं तौकं वित्सकालं च मुनिना तेन सत्कृतः इतश्चैतच्च वितरं तस्मिन् मौने पराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वे पालितं पूर्वं मया हीनं पुरं हि तत् मद्वृत्तैतैरसद्वृत्तै धर्मतः पाल्यतेन वा न जाने स प्रधानो मे सुरहस्ते सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादाधनभोजनैः अनोवृत्तिं ध्रुवं तेद्यौ कुर्वन्त्यन्यमहिवृताम् असभ्यग्व्यशीलस्ते कुर्वद्भिः सततं व्ययम् सञ्चितः सोऽति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्रासमयाभ्यासे वैश्यमेकं ददधृचौ
सपुष्टस्तेन कस्तम्भो हेतुश्चागमनेत्रकः सशोकैव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच सतं वैश्य वस्त्रयामनतो नृपं वैश्य उवाच समाधीनाम वैश्योः उत्पन्नां धनिनां कुले पुत्रदारे निरतश्च धनलोभादसाधुभिः विहीनश्च धनेर्दारे पुत्रेरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तच्च प्रबन्धुभिः सोऽहं न वेग्मे पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां च अत्र संस्थितः किन्नु ते सा गृहे क्षेममक्षेमं किन्नु साम्प्रताम् कथं ते किं नु सद्वृत्ता दर्वत्तः किं नु मे श्रुता राजोवाचो हे निरस्तो भवां लुब्धे पुत्रदारादिभिर्दनैः तेषु किं भवतः स्नेहो मनोबध्नाति मानसम् वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः ये सन्त्यत्यपि तृष्णेऽहं जनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दिते स्वैव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणैस्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनस्ते स्वप्रतेषु निष्ठुरं मार्कण्डेयुवाचौ ततस्तौ सवितौ विप्रौ तं मुनि समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमा कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कथा काञ्चि चक्रतुर्वैश्यपार्थिवौ राजोवाचो भगवन् स्वामहं पृष्टोमिच्छामेकं विदस्व तत् दुःखाय यन्मनसः स्वातित्तात् तां विना मम त्वं गजराजस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाग्नश्यो किमेतन्मुनिसत्तमः अयं तान्निष्कृतः पुत्रै दारे भृत्ते तथोज्जितः स्वजनेन च सन्त्यक्त तेषु हार्दि तथाप्यति एवमे स तथाहं च द्वावप्यत्यन्तदुःखितौ द्रष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागौ यन्मोहो ज्ञानिदोरपि ममास्य च भवत्येषा विवेकान्तस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयच्च महाभागो याति चैव पृथक् पृथक् दिवान्तः प्राणिनः केचिद्रात्राबन्धः तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः मनुजो मनुजा सत्यं किन्नुते न हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षे मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत् तथोभयोः ज्ञानेमपि सत् पश्येतान् पतङ्गान् छावचंसुषु गुणमोक्षान्धता मोहान् पीड्यमानानपि सदा मानुषामनजव्याघ्रसाभिलाषा सतां प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेन संसारस्थितिकारिणां तन्नात्र विस्मयकार्यो योगनिन्द्रा जगत्पतेः महामाया हरिश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदे चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धुहेतुश्च सैव सर्वेश्वरेश्वरी साजोवाचो भगवन् काहि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याच किन्दुजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्तो ब्रह्मविदाम्बरौ ऋषिरुवाचो नित्येव सा जगन्मूर्तिः सया सर्वमिदं ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्न च तथा लोके सा नित्याप्यभिधीयते योगनिन्द्रामिदां विष्णो जगत्ते कारणविकृते आस्तीर्यसे समभजत् कल्पन्ते भगवान् प्रभु तदा द्वाद्वसुरौ च गुरौ विख्यातो मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ सनाभिकमले विष्णुः पिता ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ च गुरौ प्रसुप्तं च जनार्दनं दृष्टा योगनिद्रां तामेकाग्रस्थितः विबोधनार्थाय हरे हरिनेत्र कृतालयं विश्वेश्वरीं जगद्धात्रीं ते संहारकारिणीं निन्द्रां भगवतीं विष्णुरतुलां तेजसः प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हि वसट्कार सुरात्मिका सुधा त्वमक्षरे नित्येतिदा मात्रात्मिका सिता
अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषतः त्वमेव सन्ध्यः सावित्री त्वं देवी जन्नी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वय्येतत्पाल्यते देवी त्वमच्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संवतिरूपान्ते जगत्तश्च जगन्मये महाविद्या महामाया महामेघा महास्मृतिः महामोहा च भवती महादेवी महेश्वरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रेतमेक्षुरे तं भीतं बुद्धे बुद्धलक्षणा लज्जा पुष्टि तथा तुष्टि त्वं शान्तिक्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणो वसुण्डीं परिधाविधा सौम्या सौम्यतरा शेष सौम्येभ्य ततिसुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसदवाखिलात्मिके तच्च सर्वस्य या शक्तिः सा त्वं किं तुयसे तदा इहा त्वया जगत्स्रष्टा जगत्पाप्यति यो जगत् सोऽपि निद्रावसंनीतः कस्त्वां स्तोतु मिहेश्वर विष्णु शरीरग्रहण महमीशान एव च कारितास्ते यतो कस्त्वं कस्तोतो शक्तिमान् भवे सा त्वमित्थं प्रभावित्वेरुदारे देवी संस्थिता मोहयैतो दुरादर्शा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधच्च क्रियतामच्च हन्तुमेतौ महासुरौ ऋषिर्वाचौ एवं सुता सदा देवी तामसी तत्र वेदसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रस्य नासिका बाहु हृदयेभ्यस्तथो रसः निर्गम्य दर्शने तस्थौ ब्रह्माणो व्यक्तजन्मनः उस्तस्थौ च जगन्नाथ तया मुक्तोर्जनार्दनः एकार्णवेहि शयनात् ततः सदृशे च तौ मधुकैटभौ दुरात्मानामतिवीर्यपराक्रमौ बौद्धरक्तैषणावत्तं ब्रह्माणं जनितोद्यमौ समुत्थाय चतुस्ताभ्यां योधे भगवान् हरि पञ्चवर्षसहस्राणि बाहुप्रहरणो विभु तावप्यति बलोन्मत्तो महामाया विमोहितौ उक्तवन्तौ वरस्मत्तौ व्रियतां हृदिकेशवं श्रीभगवान् वाचौ भविता मद्यमे तुष्टो मम बुद्ध्याभावपि किमण्डेन भृत्राण यथा वृद्धे वृतं मम ऋषिर्वाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोकिताभ्यां गदितो भगवान् कमलेक्षण आवां जहीन यत्रोर्वि सलिलेन परिप्लुतः ऋषिर्वाचौ तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरशीतयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ॐ जय जय श्री मार्कण्डे पुराणे सावर्णिक मन्वन्तरे देवी माहात्म्ये मधुकैटभ नाम्ने प्रथमो श्री जगदम्बार्पणमस्तु अथ द्वितीयोऽध्यायः ॐ मध्यमचरित्रश्च विष्णुऋषिः महालक्ष्मीर्देवता उष्णिक्षन्दः शाकम्भरीशक्तिदुर्गाबीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं महालक्ष्मीर्प्रीत्यर्थे मध्यमचरित्रजपे विनियोगः अथ ध्यानम् अक्षत्रपरशुं गदैशुकुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददतिं हस्तै प्रसन्नाननां सेवे शैर्वमर्दिनीमिह लक्ष्मीं सरोजस्थिताम् ॐ ह्रीं ऋषिर्वाच देवासुरमबुद्युद्धं पूर्णमब्धशतं पुरा महिषेसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्ये देवसैन्यं पराजितं जित्वा च सकला देवानिन्द्रो भून्महिषासुरः ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य कृतास्तत्र यत्रेषा गरुडध्वजौ यथा वृत्तं तयो तद्वन्महिषासुरचेष्टितं त्रिदशा कथयामासुर्देवा विभवविस्तरम् सूर्येन्द्राग्ननिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारांश स्वयमेव अधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणाभुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वं ममरारि विचेष्टितं शरणं वः प्रपन्नास्मो वतस्तस्य विचिन्तिताम् तं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं सम्भूच भ्रकुटिकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात् ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां सक्रादीनां शरीरतः निर्गतं सुमहत्तेजः तैश्चक्यं समगच्छतौ अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तद्भुन्नारे व्याप्तलोकत्रयं त्विषा यदवच्चां भवं तेजस्तेना जायत तन्मुखम् आम्येन च भवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चन्द्रेण चाभवत्
वारुणे च जङ्घोरो निस्तम्भस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्य कौबेरेण च नासिका पश्चात्तदन्तः सम्भूतः प्राजापत्येन तेजसा नयनोत्रेतहं जघ्ने तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेज श्रवणामनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशि समुद्भवां तां विलोक्य मदं प्रापुर्मरामहिषादितः शूलं शूलाद्विनिष्कृत्य ददौ तस्यै पिनाकदृक् चक्रं च दत्तवान् कृष्ण समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्य हुतासनः मारुतो दत्तवाच्चापं बाणपूर्णे तते सुधिः वज्रमिन्द्र समुत्पाद्य कुलिशादमराधिपः ददौ तस्य सहस्राक्षो घण्टामैरावताद्गदात् कालदण्डाधमौदण्डं पासं चाम्बूर्पतिर्ददौ प्रजापतिच्चाक्षमालं ददौ ब्रह्माकमण्डलं समस्तरोमकूपेषु निजरस्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् शिरोदच्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिभ्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नुपुरो विमलो तद्वद्ग्रेवेयैकमनुत्तमम् अङ्गुल्यकररत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तश्चे परसं चाति निर्मलम् अस्त्राणनेकरूपाणि तथा भेद्यं च दंशनम् अम्लान् पङ्कजाम्मालां शिरस्यूरसि चापराम् नदज्जलतिस्तश्चे पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यसुरयापानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितम् नागहारं ददौ तश्चे दत्तेय पृथिवीमिमाम् अन्यैरपि सुहृदेभिः भूषणैरायुधस्तथा सम्मानिताननादोच्चै साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितं नभः मायतातीतमहता प्रतिशब्दो महान्भूत् चक्षुः सकलालोका समुद्रः च कम्पिरे चचालवसुधा सकलाश्च महीधरः जयेति देवाश्च मुदा तामुचु सिंहवाहिनीम् तष्टर्वमनश्चैनां भक्तिनम्रात्मूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यमरारयः सन्नद्धाखिलसन्न्यास्ते समुत्तस्तुरुदायुधाः आह्क्रिमेदिकोहाद् आभाष्य महिषासुरा अभ्यधावत्तं दब्धमशैशैर्हृदयवृतः स ददर्श ततो देवी व्याप्तलोकत्रयं त्विषा पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बरां शोभिताशेषपातालां धनुर्ज्यानीश्वनेन ताम् दिशो भुजसहस्रेण समस्ताद्व्याप्य संस्थितां ततः प्रवर्तय युद्धं तया दिव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादिपीतदिगन्तरं महिषासुरसेनानि चिक्षुराख्यो महाशुरः योधे चामरच्चान्ये चतुरङ्गबलान्वितः रतानां हितैः षड्भिर्रुद्राख्यो महासुरः अयुज्यतायुतानां च सहस्रेण महाहनु पञ्चाशद्विश्च नियुतेरशिलोमा महासुरः अयूतानां सतैः षड्भिर्वास्कलो योधैरणे गजबाजे सहस्रौघैरणैके परिवारितः मृतोरथानां कोट्या च युद्धे तस्मिन् युध्यत बिडालाख्योयुतानां च पञ्चाशद्भिरथायुतैः योधो संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतथो रथानागहे भृतः युयुधो संयुगे दिव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभुन्महिषासुरः तौमेरे भिन्दिपालैश्च शक्तिर्भिर्मुसलैस्तथा युयुधो संयुगे दिव्या खड्गे परशुपट्टिशैः केचित् चिक्षिपुः शक्ति केचित् पाशांस्तथा परे देवी खड्गप्रहारे तु ते तां हन्तो प्रचक्रमहो सापि देवे ततस्तानि शस्त्राणि चण्डिका लीलयैव प्रतिच्छेद निजशस्त्रास्त्रवर्षिणि अनायस्तानना देवी सूयमानासुरर्षिभिः मुमुचासुरदेहेषु शस्त्राणि चेश्वरी सोऽपि क्रुद्धो दतसटो दिव्या वाहनकेशरी चचारासुरसैन्येषु वनेष्वि बहुतासनः निःश्वासमुञ्चय्यश्च युध्यमानारणिम्बिका तयैव सद्य सम्भूता गणासत सहस्रशः योधोत्तय परशोभिर्बिन्दिपाला सपट्टिशः नाशयन्तो सुरगणान् देवी शक्ति प्रबृहिता अवादयन्त पटहान् गणाः शङ्खास्तथा परे मृदङ्गाच्च तैवन्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजगान् महासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भूविपाशेन बद्ध्वा चान्यान् निकर्षयत् केचिद्विद्धा कृताः तीक्ष्णै खड्गपातै तथा परे निपोथिता निपातेन गदया भुविसेरते वेमुश्च केचिद्रुधिरं मुसलेन वृषंहताः केचिन्ने पतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तराः सर्वगुणैः कृता केचिद्रणाजिरे सेनानुकारिणः प्राणान् मुमुचु स्त्रीदशार्दनाः केशांश्चित्पावच्छिन्नाच्छिन्नग्रीवास्तथा परे शिरांशि पेतुरन्येषामन्ये बद्धे मदारितः गच्छन्न जङ्गास्त्वपरे पेतुर्व्या महासुरः एकभावक्षिचरणा केचिद्देव्यादिधा कृताः
छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिताः कबन्धाश्रयुधुर्दैव्या गृहीतपरमाविदः नरुतश्चापरैतत्र युद्धं दुर्यलयाश्रितः वन्दाच्छिन्नशिरसः खड्गशक्त्युष्टिपाणयः तिष्ठतिष्ठेति भासन्तो देवी मन्ये महासुराः आततैरसनागास्वै रसुरैश्च वसुन्धरा अगम्यासां वत्रत्र यत्र बुच्च महारणः शोणितौ गा महानद्य सद्यस्तत्र प्रशुश्रुवु मध्ये च सुरसैन्यस्य वारणासुरवाजिनां क्षणेन तद्महासैन्यमसुराणां तथाम्बिकां निन्नेक्षयं तथा बह्ने तृणदारु महाजयं स च सिंहो महानाद मुत्सुजन्तुतकेसर शरीरेभ्यो मरारीणामसूनीव विचिन्वति देव्या गणैस्ततैस्तत्र कृतं युद्धं महासुरै यथेषां तथुरुदेवा पुष्पवृष्टिमुचो देवी होम जय जय श्री मार्कण्डेय पुराणे सावरणिकमन मंत्रे देवी महात्म्ये महिषासुरसैन्यवधू नामौ द्वितीयो श्री जगदम्बार्पणमस्तु अथ तृतीयोऽध्यायः ध्यानमौ उद्धितभानुसहस्रकान्तिमरुणः क्षोभां क्षीरोमालिकां रक्तालिप्तपयोधरां जपवटी विद्यामभीतिं वरं हस्ताब्धैर्ददतिं त्रिनेत्रविलसत् द्वक्त्रारविन्दस्त्रियं देवी बद्धहिमासुरत्नमुकुटां वन्दे रविन्दस्थिताम् ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुर सेनानि चिक्षुरः कोपाजयो योद्धुमथाम्बिकाम् देवी सुरवर्षेण ववर्षे समरे सुरः यथा मेरोग्रे संघं तोयवर्षेण तोयदः तस्य चित्वा ततो देवी लीलयेव सरोत्करान् जगान्तुर्गान् बाणैर्यन्तारं चैव वाजिनाम् छेद च धनुस्तद्यो ध्वनि च ते समस्त्रितां बिभ्याग चैव गात्रेषु छिन्नधन्वानमासुगैः सच्चिन्नधनवा विरथो हताश्वो हतसारथिः अभ्यदावततां देवीं खड्गचर्मधरोऽसुरः सिंहमात्य खड्गेन दक्षधारेण मूर्धनि आजगानभुजे सव्ये देवीमप्येति वेगवान् तस्या खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राह शूलं च कोपादरुणलोचन विक्षेप च सतस्तत्तो भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बविभाम्बरात् दृष्ट्वा तदा पदच्छूलं देवी शूलममुञ्चत तत्शूलं सदा तेन नीतं स च महासुरः तस्मिन् महावीर्ये महीपश्य समुपदौ आजगामगजारूढ चामरसत्रिधादनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिकाधृतं हुङ्काराभिहता भूमौ पातयामास निष्प्रभाम् भावनां शक्ते निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरशूलं बाणैस्तदपि साञ्चिनात् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युधे तेनोच्चैस्त्रिदशारिणः युद्धमानो ततस्तोस्मन्भागान् महीगतौ यूधातैति संवृद्धो प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रच्चारणे देव्या शिलावृक्षादिभिर्हतः दंष्टमुष्टितरैलिच्चे करालच्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतं भास्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्तकम् उग्रा च मृगभिर्यं च तथैवं च हन्महानं त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरीं विडालस्यासिनाकायात् पातयामास वैशिरः दुर्धरं दुर्मुखं चोभौ शरे निन्ये यमक्षयम् एवं संक्षीय महानेतु स्वसैन्ये महिषासुरः महिषेण स्वरूपेण त्रासयामास तान् गणान् महर्षीन् तुण्डप्रहारेण क्षुरुक्षेपेस्तथा परान् लङ्गुलताडिताश्चान्यान् शृङ्गाभ्यां च विदारितान् भेगेन काञ्चिन्दपरान् नादेन भ्रमणेन च निःश्वासान् पवदैनान्यान् पातयामास भूतले निपात्य प्रमथानीकम् अभ्यधावतसोऽसुर सिंहं हन्तुं महादेव्यः कोपं चक्रे ततोऽम्बिका कोपान् महावीर्यसुरष्टन्न महितलः शृङ्गाभ्यां पर्वतानुक्तां चिक्षेप च नादचौ वेगभ्रमणविक्षोणा महितस्य वसीदित लङ्गुलेन तश्चाब्दि प्लावयामास सर्वतः तं खड्गं विभिन्ना च खड्गं खण्डं योजना श्वासानिलात्ता सततो निपेतिरुदवसोचला इति क्रोधस्माद्मातं मापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्विधाय तदा करोत् सा चित्वा तच्च भीपासं तं बबन्धं महासुरं तत्याज महितं रूपं सोऽपि वृद्धो महावृधै ततः सिंहो भवत्सद्यो यावत् तस्य अम्बिकाशिर छिनत् तावत् पुरुषः खड्गपाणिरदृश्यत तथैवासु पुरुषं देवी चिच्छेद सायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं च कर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निर्गृन्तत ततो महासुरो भूयो माहिसं वपुरास्थितः तथैव क्षोभयामाश त्रैलोक्यं सचराचरम् ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमं पपो पुनः पुनश्चैव जहासारुणलोचना नदचासुरस्वपि बलवीर्यमदद्भुतौ विषाणाभ्यां च चक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितास्तेन चूर्णयन्ती सरोत्करे उवाच तं मदोद्धूतं मुखरागाकुलाक्षरां देव्युवाचौ गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहं मया तैः हतत्रैव गर्दयन्त्याशु देवतः ऋषिरुवाच एवमुक्त्वा
कृत्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमुताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखातितः अर्धनिष्क्रान्त एवाशे दिव्याभिर्यसंवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरौ तया महासिना देव्या शिरच्छित्वा निपातितः ततो कृतं सर्वं दैत्यसैन्यं ननाद च प्रहर्षं च परं जग्गो सकला देवतागणः दुष्टुवस्तां सुरां देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नन्दुतुत्साप्सरुगणाः जय जय श्रीमार्कण्डे पुराणे सावरणिकमन्वन्तरे देवी माहात्म्ये महिषासुरवधो नामौ तृतीयो श्रीजगदम्बार्पणमस्तु। अथ चतुर्थोऽध्यायः कालाभ्राभां कटाक्षैररिकलभेदां भूलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करे रुद्धहन्त्रीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदशपरिभूतां सेवितां सिद्धकामैः। ॐ ऋषिर्वाच शक्राधयः सुरगणा निहतेतिभिर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या मां तोष्टुवो प्रणतिनाम्रशिरोधरां सा वाग्विप्रहर्षपुलकोद्गमचारुदेहा देव्याहया ततमिदं जगदात्मशक्त्या निश्चय सदेह भगणशक्तिसमूहमृत्या कामम्बिकामखिल देवमहर्षि पूज्यं भक्त्या न तस्म विदधातु शुभानिशानो यस्याः प्रभावमतुलं भगवाननन्तो ब्रह्माहरश्च न हि वक्तुमलं बलं च सा चण्डिका किल जगत्परिपालनाय नाशाय च शुभभयस्य मतिं करोतु या स्त्रीः त्वयं सकृतिनां भवनेश्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धेः श्रद्धा सतां कुलजनं प्रभवस्य लज्जा कान्त्वा न तास्म परिपालय देवि विश्वम् किं वर्णयामि तव रूपमचिन्त्य मेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषै नर्घ्नायते हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मुखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतु रुच्चार्यसे त्वमतये वजनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारै मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषै विद्यासि सा भगवती परमाहि देवी शब्दात्मिका सुविमलर्गजुषां निधानमद्गीतराम्यपदपाठवतां च संज्ञा देवी त्रयी भगवती भवभावनाय अर्चा च सर्वजगतां परमार्तिहन्त्री मेधासि देवि विदिता किल सहस्रसार दुर्गास्य दुर्ग भवसागरनौरसङ्घा श्रीकैटभारिहृदये ककृता दिवासा गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा तत्सहसममिलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रवृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्टिभातु देवि कुपितं भ्रकुटीकरालमुद्यत्स साङ्कसदृशत्सभिहन्य सद्यः प्राणान्मुमोच
महिषस्तदतीव चित्रं निर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतत् नीतं बलं सुविपुलं महिषासुरस्य सम्मता जनपदेषु धनानि तेषां यसां चिन च शीदति बन्धुवर्गः धन्यस्त एव निवृत्तात्मजभृत्यदार येषां सदाभ्युदयता भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माण्यत्यादतः प्रतिदिनं सकृतिं करोति स्वर्गं प्रयाचित ततो भवति प्रसादं लोकत्रयेऽपि फलदा ननु देवि तेन दीर्घै स्मृता हरति भीतिमशेषजन्तो स्वस्थै स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदाद्रचित्ता येभिर्हतैः जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भास्म सर्वासुरान्रयिषु यत्प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि सहस्रपूता इत्थं मतिर्भवति ते स्वहितेषु साध्वी खड्गप्रभानिकरविस्फुरणै तथोऽग्रे शूलाग्रकान्ति निबहेन दशोत्सुराणाम् इन्दागता विलयमंसुमदिन्दुखण्डं योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तसमनं तव देवि शीलं रूपं तथैतदभिचिन्त्यमतुल्यमन्यैः विजयं च हन्प्रहृतदेव पराक्रमाणं वैरिष्वपि प्रकटितै वदया त्वयेतं येनोपमः भवतु ते च पराक्रमाश्च रूपं च शत्रुभयकार्यतिहारिपुत्र चित्ते कृपा समरनिष्ठुरता च द्रष्टा तय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन रात्रं त्वया समरमूर्धनितेऽपि हत्वा पीतादिवं रिपुगणा भयमप्यपास्तमस्माकमुन्मदसुर विभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टासुनेन पाहि चापज्ञाने सुनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चान्त्यर्थघोराणि तेरस्मां तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिर्वाच एवं स्तुता सुरै दिव्यै कुसुमै नन्दनोद्भवै अर्चितां जगतां धात्रै तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशे दिव्यै धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् शुरान् देव्युवाच ईदृशां त्रिदशां सर्वे यदस्मत्तौमिवाञ्छितं देवावुचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयां निहतः शत्रु रस्माकं महिषासुर यदि चापि वरोदेय त्वयास्माकं महेश्वरी संस्मृता त्वं नो हिंसेतः परमापदौ यच्चमर्चत वैरेभिः त्वं तुष्यत्यमलानने तस्य वित्तर्दिविभवेर्धनदारादिसम्पदां वृद्धये स्वत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके ऋषिर्वाच इति प्रसादिता देवै जगतुर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभुर्भान्तहिता नृपौ इत्येतत्कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितेशिणी पुनश्च गौरीदेहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयो रक्षणाय च लोकानां देवानामुपकारिणी तत्सुनो समयाख्यातं यथावत् कथयामि ते ॐ जय जय श्री मार्कण्डे पुराणे सावर्णिकमन्वन्तरे देवी माहात्म्ये सक्रादे स्तुतिर्नामौ चतुर्थो श्रीजगदम्बार्पणमस्तु अथ पञ्चमोऽध्यायः ओमश्च श्री उत्तरचरित्रश्च रुद्रऋषिः महासरस्वती देवता अनुष्टुप्छन्दः भीमाशक्तिभ्रामरी बीजं सूर्यस्तत्त्वं रामभेदस्वरूपं महासरस्वती प्रीत्यर्थे
उत्तरचरित्रपाठे विनियोगः अथ ध्यानं मौ घण्टाशूलहलानि शङ्खमुचले चक्रं धनुत्सायकं हस्ताब्धिर्ददतिं घनान्तविलसत् शीतां सतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगतां माधारभूतां महा उर्भामत्र सरस्वतीम् अनुभजे शुम्भादिदैत्यादिनीम्। ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां सचीपते त्रैलोक्यं यज्ञभागाश्च रता मदाबलाश्रया तावेवासुरतां दद्भौ अधिकारं तथैन्दवं कौमेरे मतयाभ्यं च चक्राते वरुणश्च च तावेव पवनार्दिं च चक्रतु वन्यकर्म च ततो देवा विनिर्धूता भ्रष्टराज्या पराजिताः ताधिकारास्तीदृशां ताभ्यां सर्वे निराकृतः महासुराभ्यां तां देवी संस्मरत्य पराजितां तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं जगैश्वरं जग्मुर्तत्र ततो देवी विष्णुमायां प्रतष्टुवौ देवाः ऊचु नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियता प्रणता स्मृताम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चन्द्ररूपिण्यै सुखायै सततं नमः कल्याणी प्रणतां मृद्यै सिद्ध्यै कुर्मो नमो नमः नृत्ये ब्रूतां लक्ष्मै सर्वाण्येते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै घात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै दिव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु धृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाकिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चीतिरूपेण या कृष्णौ मे तद्वाप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरे पूर्वमभीष्टसंशयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सानसुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतं चोद्धतदैत्यतापितैः रश्माभिरीशा च सुरै नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवादियुक्तानां
देवानां तत्र पार्वती स्नातुमभ्याययो तो ये जानव्या नृपनन्दन सा ब्रवीत्तान्तरान् शुभ्रो भवद्भिस्तुवतैत्रिका शरीरकोशतश्च समुद्भूता भविष्यवा स्तोत्रं ममेतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भैः पराजितैः शरीरकोशादत्तश्च पार्वत्या निस्ताम्बिका कोशिकेति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णावुच्चापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया तम्बिकां परं रूपं बिभ्राणां सुमनोहरां ददर्श चण्डमुण्डश्च वृत्त्यशुम्भनिशुम्भयो ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते श्रीमहाराज वासयन्ती हिमाचलम् दैवताद्रकचिद्रूपं दृष्टं केनचिदुत्तमं नायता काप्यसौ देहि गुह्यतां चासुरेश्वरौ स्त्रीरत्नमतिचार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठन्ति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मनयो गजास्वादिनि विप्रभौ त्रैलोक्ये तु समस्तानि साम्प्रतं भ्रान्तिते गृहे ऐरावत समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैस्रवाहयः विमानं हंससंयुक्तौ मेततिष्ठन्ति थेङ्गुणे रत्नभूतमहानीतं यदा सिद्धे ततोद्भुतम् निधीरे स महापद्म समानीतो धनेश्वरात् किञ्जल्किनी ददौ चाब्धिर्माला मम्लानपङ्कजा तत्रं ते वारुणं गेहे काञ्चनस्त्राभितिष्ठति यथायं चन्दनवरौ या पुराचित् प्रजापते मृत्योरुत्क्रान्तिदा नाम शक्तिरीश त्वयारुता पाशः शलीलराजस्य भ्रातुस्तवः परिग्रवे निसम्भश्चाब्दजाताच्चौ समत्ता रत्नजातयः वह्नैरपे ददौ तुभ्यौ मग्निसौ चैच भाससि एवं दैत्येन्द्ररत्नानि समस्तान्यारुतानि ते स्त्रीरत्नमेषा कल्याणि त्वया कस्मान्न गृह्यते ऋषिर्वाचौ निसम्भेति वचस्तुम्भौ स तदा चण्डमुण्डयौ प्रेषयामास सुग्रीवं दूतं दिव्या महासुरम् इति चेतित वक्तव्या सा गत्वा वचनान् मम तदा चाप्येति सम्प्रीत्या तया कार्यं त्वया लघु स तत्र गत्वा यत्र ते शैलोदेशेति शोभने सा देवी तां ततः प्राह लक्ष्मणं मधुरया गिरा दूत उवाच देवी दैत्येश्वरः शुम्भ त्रैलोक्ये परमेश्वर दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः व्याहताग्निसर्वासु यशदा देवयोनिषु निर्जिताखिलदैत्यानि स यदाह शृणस्वतत् मम त्रैलोक्यमखिलं मम देवावसानुगः यज्ञभागानहं सर्वान् उपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हत्वा देवेन्द्रवाहनं क्षीरोदमथनोद्भूत मस्वरत्नं ममामरै उच्चे सवसंज्ञं तत्प्रणिपत्य समर्पिता यानि चान्याच देवेषु गन्धर्वेषु च रत्नभूतानि भूतानि तायि मह्येव शोभने स्त्रीरत्नभूता त्वां देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् मां भामानुजं वापि निसम्भवरविक्रमं भजत्वं जञ्जलापाङ्गी रत्नभूतासि भय्यतः परमेश्वर्यमतुलं प्राप्स्यते मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिर्वाचो इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मृता जगौ दुर्गा भगवती भद्रा येदं धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्यादिप्रियशुम्भो निशुम्भश्चापि तादृशः किं तत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिफलो लोके समे भर्ता भविष्यति तदा गच्छत सम्भोत्र निसम्भो भामहासुरः मां जित्वा किञ्जरेणात्र पाणिं गृह्णात् मे लघु दूत उवाच अवलिप्तासि मयि त्वं देवी ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमान् तिष्ठेत् अग्रे शुम्भनिशुम्भयोः अन्यसामपि दैत्यानां सर्वैधे भानभैयुधि तिष्ठन्ते सम्मुखे देवी किं पुनः स्त्रीत्वमेकिका इन्द्राद्या सकला देवा तस्थुर्येषां न संयुगे शुम्भादितां च कथं तेषां स्त्रीप्रयास्यसि सम्मुखम् त्वं गच्छ मयोर्वक्ता पार्श्वं सम्भनिशुम्भयोः केशाकीर्षणनिर्धूतौ गौरवामागमिष्यति देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चाति विद्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा त्वं गच्छ मयोक्तक्ते यदेतत्सर्वमादृतः तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत् ॐ जय जय श्रीमार्कण्डेयपुराणे सावर्णिकमन्वन्तरे देवी माहात्म्ये देव्यादुतसंवादो नाम पञ्चमो श्रीजगदम्बार्पणमस्तु अथ षष्ठोऽध्यायः ध्यानं वौ नागाधीश्वरविष्टरां फणिफणौ तं सौररत्नावलिं भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भाषितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वगणेश्वरभैरवाङ्गनिलयां
पद्मावतीं चिन्तये। ॐ ऋषिर्वाच इत्याकर्णवचो देव्या सदूतोमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात्। तच्च दूतश्च तद्वार्क्यो मार्कण्यासुरराट ततः क्रोधः प्राह दैत्यानां मदीपं धूम्रलोचनम्। हे धूम्रलोचनासु त्वं स्वसैन्यपरिवारित तामानय बलाद्दुष्टां केशाकर्षणविह्वलां। तत्परित्राणदः कञ्चित् ददेवोत्तिष्ठते परः सहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिर्वाच तेनाग्नप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचन वृतः षष्ट्यां सहस्राणाम् असुराणां दूतं ययौ। स दृष्ट्वां दतं दो देवी तुहिनाचल संस्थितां जगादोच्चे प्रयाहीति मूलं शुम्भनि शुम्भयोः। न चेत् प्रीत्याद भवति मद्भर्तारमुपेष्यति ततो बलान्नयाम्येष केशाकर्षणविह्वलां। देव्युवाचो दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्यसि महामेवं तथा किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तसोऽभिगावत्ताम् असुरो धूम्रलोचनो हुङ्कारणेव तं भस्मसात् चकाराम्बिका ततः। ततः क्रुद्धं महासैन्यम् असुराणां दताम्बिकां बभर्षसायके तृष्णे तथा शक्ति परस्वधै। ततो दुतशटः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्यासु वाहनः। काञ्चित्करप्रहारेण दैत्याश्चाश्चेन चापरान् आक्राम्य चाजगरिन्नान्यान् सजगान महासुरान्। केशाञ्चित् पातयामास नखे कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि पृथ्वान् पृथक्। गच्छन्न बाहु शिरसि कृतः तेन तथापरे पपौ च रुधिरं कोठादन्येषां धृतकेशरः। क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना। कृत्वा तमसरं देव्या निहतं धूम्रलोचनं बलं च सहितं कृष्णं देवी केसरिणा दितौ। सुगोपदैत्याधिपति शुम्भ प्रस्फुत्य तद्रः अज्ञापयामास ततौ चण्डमुण्डो महासुरो। हे चण्ड हे मुण्डबले बहुभिः परिवारितौ तथा गच्छति गत्वा सा समान्यतां लघु। केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वे असुरैर्विनिहन्यताम्। तस्या हतायां दुष्टायां सिंहे च विनिपातितै शीघ्रमाघम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। ओम जय जय श्री मार्कण्डेय पुराणे सावर्णिक मनमंतरे देवी महात्म्ये सुम्मनि सुम्वसेनानि धूम्रलोचनो नामो षष्ठो श्रीजगदम्बार्पणमस्तु। अथ सप्तमोऽध्यायः ध्यानम् ध्यायेयं रत्नपीठे सुखकलपटितं तृणवतीं चामलाङ्गीं न्यस्त्रैकाङ्घ्रिं सरोजे शशितकलधरां भल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमधां चित्रकोद्भाषिभालाम्। ॐ ऋषिर्वाच आज्ञाप्तास्ति ततो दैत्या चण्डमुण्डपुरोगमा चतुरङ्गबलोपेता ययुरभ्युदितादुदाः। धृसुत ततो देवी भीषद्वासां व्यवस्थितां सिंहस्य परिसेन्द्रेन्द्र शृङ्गे महति काञ्चने। ते दृष्ट्वा तां समादातुम् उद्यमं चक्रुरुद्यता आकृष्टा चापासिधरा तथान्ये तत्समीपगाः। तथा कोपं चकारोच्चे रम्बिका दानरीं प्रति कोपेन चास्य वदनं मत्स्यवरनां वदत्तदा। भ्रुकुटीकुटिटा तस्य ललाटफलकाद्युतं कालीकरालवदना विनिष्कान्तासि पासिनी। विचित्रकटवाङ्गधरा नरमाला विभूषणा दिवि चरमा परिगाना लक्षमासाति भैरवा। अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापुरुद्दिग्मुखा। सवेगेना विपतिता दातयन्ती महासुरान् सैन्ये तत्र सुरारेणामभक्षयत तद्बलम्। पाशृङ्ग्राहाङ्कुशग्राहि योगघण्टासमन्वितान् समादायेकहस्तेन मुखे निक्षेप वारणान्। तथैव धन्तुर्घे रथं सारथिना सह यक्षपवक्त्रे दशनै चर्वन्त्यतिभैरवम्। एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यं पुरुषान्यमपोथयत्। धैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरै मुखेन जग्राहरुषा दर्शनै मतिनान्यपि। बलिनां तद्बलं सर्वम् असुराणां दुरात्मनां ममर्दा भक्षयश्चान्यान् अन्यास्ताडयत् तथा। नेता केचित् खड्वाङ्गताडिता जग्मुर्विनाशमसुरा दन्ताग्राभिहिता तथा। क्षणेन तद्बलं सर्वम् असुराणां निपातितं दृष्ट्वा चण्डोऽभिदुद्राव तां कालीमतिभीषणाम्। सर्ववर्षे महाभीमे भीष्माक्षी ता महासुरौ साधयामाश चक्रै च मुण्डः क्षिप्तैः सहस्रशौ। तानि चक्राण्यनेकानि विसमानानि तन्मुखं बभूर्यथार्कबिम्बानि सुबहूनि घनोदरम्। ततो जहासातिरुजा भीमं भैरवनादिनी कारीकलालवक्त्रात्र दुर्दधनोज्ज्वला। उत्थाय च महासिंहं देवी चण्डमधावत् गृहीत्वा चास्य केशेषु शिरस्येनाचिनाचिन। तथा मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डं निपातितं तमप्यत्पादयद्भूमौ सा खड्गाभिहितं दृशा। हतशेषं ततः सैन्यं
दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरम् रज्जन्नज्जगालित्वौ गृहीत्वा मुण्डमेव च प्राह प्रच प्रचण्डाटौ मित्रमेत्र च चण्डिकां मया तवात्रोपरुतौ चण्डमुण्डो महावसु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानितो ततो दृष्ट्वा चण्डमुण्डो महासुरौ वाचकालिं कल्याणीं ललितं चण्डिकावचः यस्मात् चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि ॐ जय जय श्रीमार्कण्डे पुराणे सावर्णिकमन्वन्तरे देवी माहात्म्ये चण्डमुण्डो नाम्ने सप्तमो श्रीजगदम्बार्पणमस्तु अथ अष्टमोऽध्यायः करुणां करुणां तरङ्गिताक्षीं घृतपाशाङ्कुशबाणचापहस्तां अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम् ॐ ऋषिर्वाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु शैत्येष्वसुरेश्वरा ततः कोपपराधीनौ चेता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य स्वबलैर्दैत्या षडशीतिरुदायुधा कम्बूनां चतुरशीति निर्यान्तु स्वबले वृताः कोटिपर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाग्नया कालकादौरुदा मौर्य कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाभ्यासुरपतिः शुम्भो भैरवशासनः निर्जिघाम महासैन्य सहस्रैभो विवृतः आयान्तं चण्डिका दृष्ट्वा तच्चन्यमतिभीषणं ज्यास्वने पुर्यामास धरणी गगनान्तरम् ततस्त्युहो महानादौ मृत्युव कृतवान् नृपौ घण्टासुनेन तन्नादौ मम्बिका चोपबृंहयतौ धनुर्जासिंह घण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणे काली जिज्ञे विस्तारितानना तं निनादामुपसृत्य दैत्यसैन्ये चतुर्दिशं देवी सिंहस्तथा काली सर्वंसैर्परिवारितः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषं भवायामरसिंहानाम् अतिवीर्यबलान्विताः ब्रह्मेश गृहविष्णूनां तथे चन्द्रचिक्षत्तयौ शरीरेभ्यो विनिष्क्रम्यौ तद्रूपे चण्डिकायै यस्य देवस्य यद्रूपं यथा भूषणवाहनं यद्वदेवी तत्शक्ति रसुरान्योद्धुमाययो हंसयुक्त विमानक्ते सहस्रक्षत्रकमण्डलो आयता ब्रह्मणशक्तिर्ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिमलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना युद्धमभ्यायो दैत्यानम्बिका गृहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा सार्ग खड्गहस्ताभ्युपाययो यज्ञवाराहमतुलं रूपं या बिभ्रतो हरे शक्तिसाप्यायो तत्र वाराहे बिभ्रति तनु नारसिंही नृसिंहस्य बिभ्रति सदृशं बभू प्राप्ता तत्र सदाक्षेप च क्षिप्तनक्षत्रसंहति वज्रहस्ता तथैवेन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयनां यथा शक्तिर् तथैव च वज्रहस्ता देवेन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा तथा परिवृत्ता विरिशानो देवशक्तिभिः अन्यतामसुरा शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा सतनिनादिनी सा चाह धूम्रजटिलौ विषाणामपराजिता दुतत्वं गच्छ भगवन् पार्श्वं शुम्भनि शुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्भितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रानुपदां देवासन्तोहविर्भुजः इयं प्रयादपातालं हृदे जीवितमिच्छतः बलाबले पादथ चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छ तदप्यन्तु मत्शिवापिशितेन वः ततो नियुक्तदैत्येन तया देव्या शिवस्वयं शिवदूतेऽधि लोकेऽस्मिन् ततश्चाख्यातिभागता तेऽपि श्रुत्वा वचो दिव्या सर्वाख्यातं महासुरा अमरसा पुरिता जग्मुर् यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे सरशक्तिष्टवृष्टिभिः भुवर्षोरुद्धतां वर्षास्तां देवीमपरारयौ सा च तान् प्रहितान् बाणान् शूलशक्तिपरस्वदान् चिच्छेदलीयात्मात धनुर्मुक्तेर्महेशुभिः तस्याकृतस्तथा काली शूलपातविदाहरितान् कटुभाङ्गपोतितान् च हरिं कुर्वन्ति व्यतिरत्तदा कमण्डलो जलाक्षेप हत विजयान् हतौजस ब्रह्माणि चाकरोच्छत्रुन् येन स्मदावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याजगान कौमारी तथा शक्त्यादिकोपना ऐन्द्रीकुलिसपातेन शतसो दैत्यदानवः हेतुर्विदारिता पृथिव्यां रुधिरोगप्रवर्षिणः खण्डप्रहारविधिभस्ता द्रष्टाग्रवक्षतपक्षतौ वराहमृत्यां नपदं चक्रेण च विदारितः नखैर्विदारिताश्चान्यान् भक्षयन्ति महासुरान् नारसिंही च राजौ नादापूर्णदिगम्बरा चण्डाटहाटैरसुरा शिवदूत्य विदुषितः हेतुपृथिव्यां पतितां चाञ्चखादादचाधया इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्टाविपाये विधेर्
जनेनेसुर्देवारि सैनिकाः बलान् बलान् दृष्ट्वा दैत्यान् मातृघ्नादितान् युद्धमभ्यायो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुरिदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरा योधोऽसौ गदापाणि हरीन्द्रशक्त्या महासुरः ततश्चेन्द्रैर्वज्रेणौ रक्तबीजमताडयत् कुलिसेना हतस्यासु बहु शुश्रावशोणितं समुत्तस्तु ततो योद्धा तद्रूपा तत्पराक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषादाता तद्विद्य बहुविक्रमः तेतापि युधुस्तत्र पुरुषा रक्तसम्भवा समं मातृभिरत्युग्र शस्त्रपाताति भीषणाम् पुनश्च वज्रपातेन क्षतमश्च शिरो यदा दुवाह रक्तं पुरुषः ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया तडयामास ऐन्द्रितमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्त्रावसम्भवैः सहस्रक्षो जगद्व्याप्तं तत्प्रमाणे महासुरैः शक्त्या जगान कौमारी वाराही च महासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गदया दैत्यौ सर्वाये वाहनत्पृथग् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपात्रियो वे रक्तौक तेना संसत्सौ सुराः हेचरासम्भूतै रसुरैः सकलं जगत् व्याप्तमाशि ततो देभ्यः भयमाजग्मरुत्तमम् तान् विसन्नान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालिं चामुण्डे विस्तीर्णं वदनं कुरु वस्त्रत्रपात्रसम्भूतान् रक्तबिन्दुन् महासुरान् रक्तबिन्दो प्रतिच्छत्वं वक्त्रेणानेन वेगिनः भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्य क्षीणरक्तो गमिष्यति भक्षमाणा तया चोग्रा न चोपश्यन्ति चापरे युक्तित्वा च ततो देवी शूलेनाभिजगानतम् मुखेन कालिजगृहे रक्तबीजस्य शोणितं ततो सावजगानाथ तदया तत्र चण्डिका न चास्यां वेदनां चक्रे गदापातोऽप्लिकामपि तस्याः तत्तदेहात्थो बहुसूत्रावशोणितम् ततस्तत्तद्वक्त्रेण चामुण्डा सम्प्रचिच्छति मुखे समुद्गता यस्या रक्तपातान् महासुराः चखादात चामुण्डा पपोतश्च च शोणितं देवी शूलेन वज्रेण बाणैरसिभिरुष्टिभिः जगानरक्तबीजं तं चामुण्डा पीतशोणितं सपपातमहि पृष्ठे शस्त्रशंसं समारुतः निरत्तक्ष महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलौ मवापुस्त्रे दशा नृपः तेषां मातृगणो जातो नन्ददासङ्गभोद्भुतः जय जय श्रीमार्कण्डे पुराणे सावरणिकवनमन्तरे देवी माहात्म्ये रक्तबीजो नामौ अष्टमो श्रीजगदम्बार्पणमस्तु। अथ नवमोऽध्यायः ध्यानम् बन्धुककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः
बिभ्राणमिन्दुसकला वरणं त्रिनेत्रौ मर्दाम्बिके शमनिशं वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवदाश्रितं। भूयस्त्रेषामहं त्रोतो रक्तबीजे निपातिते चकारसम्भूयत्कर्मौ निसंवच्चादिकोपनः। ऋषिर्वाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हते स्वन्येषु चाहवे। हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहम् अभ्यधावन्निशुम्भोऽथौ मुख्यया सुरसेनया। तैष्याकृतस्तथा पृष्ठे पार्श्वयोश्च महासुरा सन्तष्टोष्टुप्ता क्रुद्धा हन्तुं देवीमुपाययु। आजगाम महावीर्यः शुम्भोऽपि स्वबले वृतः निहन्तो चण्डिकां कोपात् कृत्वा युद्धं तमातृभिः। ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयो सरवर्षमतीवग्रं मेघयोरिव वर्षतोः। चिच्छेदास्तास्त्रास्ताभ्यां चण्डिका स्वस्तरोत्करैः ताडयामास साङ्गेषु शस्त्रौगैरसुरेश्वरौ। निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मुर्निशीहं देव्या वाहनमुत्तमम्। ताडिते वाहने देवी शूरप्रेणाशमुत्तमं निशुम्भस्यासु चिच्छेदौ चर्मचाप्यचन्द्रकम्। छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुर तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागता। कूपात्मादौ निशुम्भोऽथौ शूलं जग्राहदानवौ आयन्तं मुष्टिपातेनौ देवी चापि चूर्णयात्। आविद्यातग्धांसोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्वत्ममागता। ततः परशुहस्तं तं यायान्तं दैत्यपुङ्गवम् आहत्यं देवी बाणौघै रपातयत भूतले। तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्ध प्रजयो हन्तुमम्बिकां। सरसस्ततात्युच्चै गृहीतः परमायुधैः भुजैरष्टाभिरतुलैः भप्याशे शम्भभूनभः। तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्यास्वदं सापि धनुश्चकारातीव दुस्सहम्। पूरयामास ककुभौ निजघण्टासनेन च समस्तदैत्यसैन्यानां तेजोवधविदायिनां। ततः सिंहो महानाद त्याजितेव महामदे पूरयामास गगनं गां तथैव दिशो दश। ततः काले समुत्पत्य गगनं स्मत्ताडयत् कराभ्यां तन्निनादेन प्राङ्कन्तेनातिरोहितः। अट्टाट्टासमशिवं शिवदूती चकारः ते शब्देन सुरास्तेषु शुम्भः कोपं परं ययौ। दुरात्मं तिष्ठ तिष्ठेति व्याजहाराम्बिका यदा यदा यत्यभिहितं देवीराकाशसंस्थितैः। शुम्भेनागत्य आसक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभा सा निरस्ता महोल्कया। सिंहनादेन शुम्भस्यो व्याप्तं लोकत्रयान्तरं दीर्घातनिस्सनो गौरौ जितवानवनीपते। शुम्भमुक्ताञ्चरान् देवी शुम्भस्तत्प्रतिहताञ्चरान् विच्छेद स्वसरैरुग्रे शतशोथ सहस्रश। ततः सा चण्डिका क्रुद्ध्वा शूलेनाभिजिगानतं स तदाभिहतौ भूमौ मूर्छितो निपातः। ततो निशुम्भ सम्प्राप्य चेतनामात्तकार्मुका आजगानशरैर्देवीं कालीं केसरिणं तथा। पुनश्च कृत्वा बाहुनां मयूतं धनुजहित्वरौ चक्रायुधेन दितिच्छादयामास चण्डिकां। ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेवतानि चक्राणि स्वसरैषायकांस्ततान्। ततो निशुम्भो वेगेनौ गदामादाय चण्डिकाम् अभ्यधावत् वै हन्तौ दैत्यसैन्यसमावृतः। तस्यापतत एवासु गदां चिच्छेष चण्डिकां खड्गेन शतधारेण शतशूलं समाददे। शूलहस्तं समायान्तं निशुम्भं रार्दनं हृदयविभ्यागशूलेन वेगाविद्धेन चण्डिकाम्। भिन्नस्य तस्य शूलेन हृदयान्निःसृतोपरः महाबलो महावीर्य तिष्ठेति पुरुषो वदन्। तश्च निष्क्रामतो देवी प्रहस्य स्ववनत्ततौ शिरश्चिच्छेदखड्गेन ततो सावत्ततोद्भुवि। ततः सिंहश्चखादोग्रं दष्टाक्षोणाक्षिरोधरान् असुरांस्तथा काली शिवदूती तथा वरान्। कौमारी शक्तिनिर्भिन्ना केचिन्नरसुर्महासुराौ ब्रह्माणि मन्त्रपूतेन तोयेनान्ये निराकृतः। माहेश्वरी त्रिशूलेन भिन्ना पेतुस्तथा परे वाराहि तुड्डघातेन केचिच्चूर्णीकृता भुवि। खण्डं खण्डं च चक्रेण वैष्णव्यादानभाकृता वज्रेण चैन्द्रहस्ताग्रौ विमुक्तेन तथा परे। केचिन्विने सुरसुरा केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपै। जय जय श्री मार्कण्डे पुराणे सावर्णिकमन्वन्तरे देवी माहात्म्ये निशुम्भनाम नवमो श्रीजगदम्बार्पणमस्तु। अथ दशमोऽध्यायः ध्यानं उपतप्तहेमरुचिरां रविचन्द्रवह्नि नेत्रां धनुक्षरयुतां कुशस्पाशशूलं
रम्भे भुजे च ददतिं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि दुतेन्दुलेखाम् ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंहितं हन्यमानं बलं चैव शुम्भकृद्वो विद्वचः बलावलेपाद्दुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यस्य याति मानिनी देवी उवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्येता दुष्टमय्येव विसन्त्यो मद्विभूतयः ततः समस्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देव्या तनौ जग्मो धेकेवाशेतदाम्बिका देव्युवाच अहं विभूत्या बहुभिः गृहरूपेण यदा स्थिता तत्समृतं मयैकैव तिष्ठाम्याजो स्थिरो भव ऋषिरुवाच ततः प्रवृते युद्धं दिव्या शुम्भस्य चोभयौ पश्यतां सर्वदेवानां मसुराणां च दारुणां सर्वर्षैसिते शस्त्रे तथास्त्रैश्चैव दारुणि तयोर्युद्धमबुद्भूय सर्वलोकभयङ्करम् दिव्यानेत्राणि सततो मुमुच यान्यथाम्बिका भवञ्जत्तानि दैत्रेन्द्र तत्पतिघ्रातकर्तुभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयेवोग्र ओङ्कारोच्चारणादिभिः ततस्तरा सतः देवी माच्चादयतसोऽसुरः सापि तत्कुपिता देवी तनुचिच्छेव चेषुभिः छिन्ने धनुषि दैत्येन्द्र तथा शक्तिमथा ददे चिच्छेददेव चक्रेण तामपश्य करे स्थिता तथा खड्गमुपादाय तथा चन्द्रं च भानुमत् अभ्यदावत् तदा देवी दैत्यानामधिपेश्वरः तस्यापतते एवासु खड्गं चिच्छेद चण्डिका धनुर्मुक्ते शितैर्बाणै चर्मचार्ककराम्लम् तथा च तदा दैत्यौ छिन्नधन्वाभिसारथिः जग्राहमुद्गरं घोरौ अम्बिका निधनवत्यतः चिच्छेदापततस्तस्य उद्गरं निशितैश्वरैः तथापि सोऽभ्युदावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवौ दैव्यास्तं चापि सा देवी तलेन रक्षताडयत् तलप्रहाराभिहतो विपातमहि बले सदैत्यराज सहसा पुनरेव तथोत्थितः अपत्य च प्रगरोह्यच्छे देवी गगनमास्थितः तत्रापि सा निराधारा युधे चण्डिका नियुद्धं खे तदा दैत्य चण्डिका च परस्परं चक्रतु प्रथमं सिद्ध मुनिविस्मयकारकम् ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उपात्य प्रामयामाशौ चिक्षेपो धरणीतले सक्षिप्तो धरणिं प्राप्य मुष्टिमुद्यम्य वेगित अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया समायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामासु भित्त्वा शूलेन पक्षसि स गतासु पपातोर्भ्यं देवी शूलाग्रवीक्षतः चालयन् सकलां पृथ्वीं सप्तदीपांस पर्वताम् ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्वास्यमपि वापो निर्मलं च भवन्नवः पातमेघासोल्का ये प्रागासंस्ते समं ययुं सरितो मार्गवाहिन्य तथा संस्तत्र पातिते ततो देवगणः सर्वे हर्षनिर्भरमानसः बभूर्वो निहते तस्मिन् गन्धर्वो ललितं जगु अवादयन् तथैवान्ये ननुतु साप्सरसो गणा बहु पुण्यास्तथा वाता सुप्रभो बुद्धिवाकर ज्वाज्वलिक्षाग्नयः शान्ता दिग्जनितस्वनः जय जय श्रीमार्कण्डे पुराणे सावर्णिक मन्वन्तरे देवी माहात्म्ये शुम्भवद नाम दशमो श्रीजगदम्बार्पणमस्तु अथैकादशोऽध्यायः ध्यानं बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाकुशपासा भीतिकरां प्रभजे भुवनेशि ॐ ऋषिर्वाच देव्या हते तत्र महासुरेन्द्रे सेन्द्रासुरावह्निपुरोगमास्तां कात्यायनी तुष्टपुरीष्टलाभात् विकासि वक्त्राब्धविकासिता सा देवी प्रपन्नार्ति हरे प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमेश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयेतत् आप्यायते कृष्णमलङ्गवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परिमासि माया सम्मोहितं देवि समस्तमेत त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्या समस्तास्तव देवि भेदा स्त्रियः समस्ता सकला जगत्सु त्वय्येकया पूरितमम्बयेतत् का ते स्तुतिस्तव्यपरा परोक्ति सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी
संस्तुता सुतये काभा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोस्तुते कलाकष्टादिरूपेण परिणामप्रदायिनी विश्वस्य वरतो सक्ते नारायणी नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सृष्टिस्थिति विनाशानां शक्तिभूते सनातनी गुणात्रये गुणमयी नारायणी नमोस्तुते शरणागतदीनार्थ परित्राणपरायणी सर्वस्यार्तिहरे देवी नारायणी नमोस्तुते हंसयुक्त विमानस्थे ब्रह्माणी रूपधारिणी कौशंभक्षरिके देवी नारायणी नमोस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते मयूरकुक्टुकवृते महाशक्तिगरे नगे कौमारी रूपसंस्थाने नारायणी नमोस्तुते शङ्खचक्रगदा सर्ग गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोस्तुते गृहीतोग्र महाचक्रे दृष्टो द्रुतवसुन्धरे वराहरूपिणी शिवे नारायणी नमोस्तुते नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणी नमोस्तुते किरीटिनी महावज्रे सहस्रनयनोज्ज्वले धृत्रप्राणहरे चन्द्री नारायणी नमोस्तुते शिवदूती स्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणी नमोस्तुते दंष्टाकरालवदने शिरोमाला विभूषणे चामुण्डे मुन्नवतने नारायणी नमोस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टि स्वदे ध्रुवे महारात्रि महाविद्ये नारायणी नमोस्तुते मेघे सरस्वती वरे भूतिभ्राववितामसि नियते त्वं प्रसीदेशे नारायणी नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनी नमोस्तुते ज्वालाकरालवत्युग्र वशेषासुरसूदनं त्रिशूलं पातु नो भीतिर्भद्रकाली नमोस्तुते हिनत्ते तेजतेजांसि स्वनेनया पुर्या जगत् स घण्टा पातु नो देवी पापेभ्यो न स्तानि वौ असुरासुर्वसा पङ्क चर्चितस्ते करोज्ज्वल शुभाय खड्गो भवतु चण्डिके त्वां नता वयम् रोगानशेषानपहं चितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितायान्न विपन्नराणां त्वामाश्रितायाश्रयतां प्रयान्ति एतत्कृतं यत्कदनं त्वयाद्य धर्मद्विषां देवी महासुराणां रूपेरनेकै बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कन्या विद्यासु शास्त्रेषु विवेकदीपे स्वाध्येषु वाक्येषु चकातधन्या ममत्वघर्तेति महान्धकारे विभ्रामयत्ते वदतीव विश्वम् रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयोदस्य बलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरि त्वं परिपासि विश्वम् विश्वात्मिकाधारयसीति विश्वं विश्वेशवन्द्या भवती भवन्ति विश्वात्रयाये त्वयि भक्तिनम्राः देवी प्रसीद परिपालय नोरिभीते नित्यं यथा सुरवदा ददुनैव सद्य पापानि सर्वजगतां प्रशमं नयासु उत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसिद्धत्वं देवी विश्वार्तिहारिणी त्रैलोक्ये वासिना भिद्ये लोकानां वरदा भवो देवी वाच वरदाहं शुरगणा वरं यन्मनसेच्छत तं मृणुध्वं प्रयच्छामि जगतामुपकारकम् देवावचुः सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेय त्वया कार्यो मत्मद्वैरिविनाशनम् देवी वाच वैवस्वतेन्तरे प्राप्ते अष्टाविंशतितमे युगे शुम्भो निशुम्भश्चैवान्या उत्पद्येते महासुरो नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिने पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांश्च दानवान् भक्ष्यन्त्या जतानुग्रहान् विप्रचेत्तान् महासुरान् रक्तदन्ता भविष्यन्ति दाडिमे कुसुमोपमः को मां देवता स्वर्गे स्वरमर्त्यलोके च मानवा स्तुवन्तो व्यावहरिष्यन्ति सततं रक्तवन्तिकाम् भूयच्च शतवार्षिक्या मनावृष्ट्या मनं वशे मुनिभिः संस्थिता भूमौ सम्भविष्यामि योनिजा ततः सतेन नेत्राणां निरीक्षिष्यामि यन्मुनिन् कीर्तयिष्यन्ति मनुजाः शताक्षीमिति मां ततः ततोऽहमखिलं लोकौ मात्मदेहसमुद्भवै वरिष्यामि सुरासाकैरावृष्टे प्राणधारकैः साकम्भरीति विख्यातिं
तदा यास्याम्यहं भुवि तथैव वदिष्यामि दुर्गमाख्यं महासुरम् दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भूमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनिनां त्राणकारणात् तदा मां मुनयः सर्वे तोषयन्त्यानम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा अरुणाख्यत्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्ये सत्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरम् भ्रामरीति च मां लोका सदा तुष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानभुत्ता भविष्यति यदा यदावतर्याहं करिष्यामि संशयं जय जय श्री मार्कण्डेय पुराणे सावर्णिके वनमन्तरे देवी माहात्म्ये देव्यास्तुति नामो एकादशो श्रीजगदम्बार्पणमस्तु अथ द्वादशोऽध्यायः ध्यानम् विद्युत्तामसमप्रभां मृगवती स्कन्दस्थितां भीषणां कन्याभिः करवालकीटविलसः धस्ताभिरासेविताम् हस्ते चक्रगदाशिखेटविशिखान् चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे ॐ देव्युवाच एभिस्तवै च मां नित्यौ तुष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्यामि संशयम् मधुकैटवनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वत् वदं शुम्भानि शुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थानचापदा भविष्यन्ति न दारिद्र्यं न चैवेष्टवियोजनम् शत्रुतो न भयं तस्य दश्चितो वानराजतः न सत्रानलयो दोधात् कदाचिच्छं भविष्यति तस्मान्ममेतन्माहात्म्यं पठितव्यं समाहिते श्रोतव्यं स सदा भक्त्या परं स्वस्त्याय नहितात् उपसर्गानशेषां तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं समयन्मम यत्रेतत्पठ्यते सम्यक् नित्यमायतने तम सदा न विमुक्ष्यामि सान्निध्यं तत्र मे स्थितम् बलिप्रदाने पूजाय मग्निकार्ये महोत्सवे सर्वै ममैतच्चरितं मुच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजा तथा कृतं प्रतिचिच्छाम्यहं प्रीत्या वह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्या ममैतमाहात्म्यं कृत्वा भक्तिसमन्वितः सर्वाबाधाभिनिर्मुक्तो धनधान्यासुतान्विता मनुष्यो मत्प्रसादेन भविष्यति न संशयः कृत्वा ममैतमाहात्म्यं तथा चोपत्तयः शुभा पराक्रमं सयुद्धेषु जायते निर्भयः पुमान् विपवः संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वता भान्ति कर्मणि सर्वत्र तथा दुःस्वप्नदर्शने गृहपीडासु चुग्रासु माहात्म्यं शृणुयान् मम उपसर्गासमं यान्ति गृहपीडाश्च दारुणा दुःस्वप्नं च नुविदृष्टं सुस्वप्नम् उपजायते बालगृहाभिभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणां बलहानिकरं परं रक्षो भूतपिशाचानां पठनादेव नाशनम् सर्वं ममैतमाहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्ततोस्तमैः विप्राणां भोजनैर्होमेन प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण च प्रीतिमहे क्रियते सास्मिन् सकृतस्सृजे कृते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणम् तस्मै श्रुते वैदिकृतं भयं पुंसा न जायते यस्माभिस्ततयो याच्च ब्रह्मर्षिभिः कृता ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृतोस्तन्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रान् व्यातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन याज्ञस्थो वध्यो बन्धगतो विवा आकूर्णितो वा तेन स्थितपोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे भ्रूषधारुणे सर्वाबाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन् ममेतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्या
दस्यवो वैरिणस्तथा दुरादेव पलायन्ते स्मरतच्चरितं मम ऋषिर्वाच युक्तिक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्का स्वाधिकारान्यथा पुरा यज्ञभागभुजं सर्वे चक्रवे निहितारयः दैत्या च दैव्या निहते शुम्भो देवरिपोजति जगद्विध्वंसिनी तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषा पातालमाययौ एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् तय्येतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टारुद्धिं प्रयच्छति व्याप्तं तैतत् सकलं ब्रह्माण्डं मनुजेश्वरं महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मी वृद्धिप्रदा गृहे सेवाभावे तथा लक्ष्मी विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभाम् ॐ जय जय श्री मार्कण्डे पुराणे सावर्णिके मनवन्तरे देवी माहात्म्ये फलस्तुति नाम द्वादशो त्रिजगदम्बार्पणमस्तु अथ त्रयोदशोऽध्यायः ध्यानम् बालाकमण्डलापासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतिं धारयन्तीं शिवां भजे ॐ ऋषिर्वाच एतत्ते कथितं भूप देवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया तवै च वैश्ये च तथैव न विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैव नॄणां भोगस्वर्गः प्रवर्गदा मार्कण्डे उवाच इति तश्च वचः श्रुत्वा सुरथः स नराधिपः प्रणिपत्य महाभागं तं ऋषिं संस्कृतव्रतं निर्मृणोत महात्मेन राज्यापहरणेन च जगाम सद्यस्तपशे स च वैश्यो महामुने सन्दर्शनार्थमम्बाय नदीपूलिनि संस्थितः स च वैद्यस्तपस्तेपे देवी सूक्तं परं जपं तौ तस्मिन् पुलिने देव्या कृत्वा मूर्तिं महिमयीम् अर्हणा चक्रतुस्तस्य पुष्पतूपाग्नितर्पणै निराहारो यताहारो तन्मनस्कौ समाहितौ ददतुस्तौ बलिं चैव निजगाता सुरभुक्षितम् एवं समाराधयतो स्त्रीभिर्वर्षय्यतात्मनः परे तुष्टा जगद्धात्रीं प्रत्यक्षं प्राह चण्डिका देव्युवाचो यत्प्राप्यते तया भूपौ त्वया च कुलनन्दनः मतत्प्राप्यतां सर्वं परितुष्टा ददामि तत् मार्कण्डेयुवाच ततो वव्रे नृपो राजम् अभिप्रश्नजन्म जन्मनि अत्रैव निजं राज्यम् अथ शत्रुबलं बलात् कोऽपि वैश्य ततो ज्ञानं ब्रवे निर्मिणमानसो ममेत्यहामिति प्राज्ञौ सङ्गभिच्युतिकारकम् देव्युवाच स्वल्पैरहोभिनृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपुनस्खलितं तव तत्र भविष्यति ब्रूतश्च भूयसम्प्राप्यौ जन्मदेवादिवस्तुतौ सावर्णिकौ नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्य त्वया यश्च वरोस्मत्तो विवाञ्छितः तं प्रयच्छामि संसिद्ध्ये तव ज्ञानं भविष्यति मार्कण्डेयुवाचो इति दत्त्वा तयोर्देवी यथा विलसितं वरम् बभूवान्तरिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षध्वा सूर्या जन्म समासाद्य सावर्णी भविता मनो एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनु क्लीं ॐ जय जय श्री मार्कण्डे पुराणे सावर्णिके मनवन्तरे देवी माहात्म्ये सुरथवैश्यो वरप्रधान नामो त्रयोदशो श्रीजगदम्बार्पणमस्तु देवी अपराध क्षमा प्रार्थना अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरी आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी
परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्भेति चाचरेत् यां गति समवाप्नोति न तां ब्रह्मादयस्सुरः। सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीम् अनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानाद् विस्मृते भ्रान्त्या यन्यूनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्मात सच्चिदानन्दविग्रहे गृहाणां चामिमां प्रीत्या प्रसीद परमेश्वरी। गुह्यात्रे गुह्यगोप्तृत्वं गृहाणात्मकृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादान्महेश्वरी। नाराधिताशि विधिना विविधौपचारैः किं रुक्षचिन्तनपरे न कृतं वचोभिः। श्यामे त्वमेव यदि किञ्चन मय्यनाथ दत्सै कृपामुचितमं परं तवैव। आपत्सुमग्ना स्मरणं त्वदीयां करोमि दुर्गे करुणार्णवेशी। नैतत्सठत्वं मम भावयेथा सुधा तृषार्ता जननीं स्मरन्ति। जगदम्ब विचित्रमत्र किं परिपूर्णा करुणाति चिन्मयी। अपराध परम्परा परं न हि माता समुपेक्षते सुतं। मत्समःपातकी नास्ति पापघ्नी त्वत्समानहि। एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु। यथा योग्यं तथा कुरु। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सहद्रत्नवन्मकरकुण्डलहारभूषा। दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम्। जटातटान्तरोल्लस सुरापगोर्भिगाश्वरं ललाटनेत्रबिन्दुना विराजमानशेखरं लसद्विभूतिभूषितं फणीन्द्रहारमीश्वरं लसद्विभूतिभूषितं फणीन्द्रहारमीश्वरं नमामि नाटकेश्वरं भजामि हाटकेश्वरं नमामि नाटकेश्वरं भजामि हाटकेश्वरम्। पुरान्धकादिदाहकं मनोभवप्रदाहकं महाधरासिनाशकं
अभीप्सितार्थदायकं जगत्त्रयेककारकं विभाकरं वेदाकरं नमामि नाटकेश्वरं भजामि हाटकेश्वरम् मदीयमानसस्थले सदा स्तुते पदद्वयं मदीय वक्त्रपङ्कजे शिवेति चाक्षरद्वयं मदीयलोचनागतौ सदार्धचन्द्रविग्रहं नमामि नाटकेश्वर भजामि भजन्ति हाटकेश्वरं सुभक्तिभावतोत्रये भवन्ति हाटकेश्वरः प्रमाणमात्रनागराधनेन तेजसाधिका कुलेन चोखिलोन्नता नमामि नाटकेश्वर भजामि हाटकेश्वर सदाशिवोऽत्यमित्यः निशुम्भजतयोजन सदाशिवं करोति तं न संशयोऽत्र काचन अहो दयालुता महेश्वरस्य द्रश्यतां बुधा नमामि नाटकेश्वर भजा धराधरात्मजापति त्रिलोचनेश शङ्कर गिरीशचन्द्रशेखर हिराजभूषणेश्वर महेशनन्दिवाहने संरटन्दहर्निशं नमामि नाटकेश्वर भजा महेश पाहि मामुदा गिरीश पाहि मां सदा भवार्णवे निमज्जतो त्वमेव मे शीतारकरावलम्बनं जटे देहोऽधुना प्रदीयतां नमामि नाटकेश्वरं भजाटकेश्वरम् धराधरेश्वरेश्वरं शिवं निधीश्वरं स्वरं सुरासुरेश्वरं रमापतीश्वरं महेश्वरं प्रचण्डचण्डिकेश्वरं विनीतनन्दिकेश्वरं नमामि नाटकेश्वरं भजामि हाटकेश्वरं नमामि नाटकेश्वरं
भजाम्यहं केश्वरं नमामि नाटकेश्वरं भजामि हाटकेशस्य भक्त्यायो हाटकेशाष्टकं पठेत् हाटकेशौ प्रसादेन हाटकेशातमाप्नुयात् आत्मा त्वं गिरिजामती सहचरा प्राणशरीरं गृहं पूजां ते विषयोपभोगरचना निद्रा समाधिस्थितिः संचार पदयो प्रदक्षिणविधि स्तोत्राणि सर्वाङ्गिरो यद्यदि कर्म करोमि तद्दखिलं सम्भूतवाराधनं पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः। हाटकेशस्य भक्त्यायो हाटकेशाष्टकं पठेत् हाटकेशौ प्रसादेन हाटकेशातमाप्नुयात् आत्मा त्वं गिरिजामती सहचरा प्राणशरीरं गृहं पूजां ते विषयोपभोगरचना निद्रा समाधिस्थितिः संचार पदयो प्रदक्षिणविधि स्तोत्राणि सर्वाङ्गिरो यद्यदि कर्म करोमि तद्दखिलं सम्भूतवाराधनं पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः।